श्रीगुरुभ्यो नमः ॐ तत्सत् ॐ गणानां त्वा हवामहे कविं कविनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पथ आनः श्रृन्नोतिभिस्सेदसादनं श्रीमहागणपतये नमः एकदन्तं महाकायं लम्बोदरङ्गजाननं विघ्नविनाशकङ्गेवङ्रम्बं प्रणमम्यहम् ओ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवमहेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः ो सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमस्तु ते सृष्टिस्थितिविनाशानां शक्तिभूते सनातने गुणाश्रये गुणमये नारायणि नमस्तु शरनागतदीनार्तपरित्रान्परायणे सर्वस्यार्ति हरेदेविनारायणी नमुस्तुते ओ शङ्खचक्रगदाशर्ङ्गगृहीत परमायुधे प्रसीदवैष्णवीरूपे नारायणी नमुस्तुते गृहीतोग्रमहाचक्रे दंष्टुधृतवसुन्धरे वराहरूपे निशिवे नमस्तुते नमुस्तुते नृसिंहरूपेणग्रेणो हन्तुं दैत्यन्कृतोद्यमे त्रैलक्य पुत्रान सहित नारायणी नमस्तुते ओ तप्तकांचन गौरांगी राधां वृंदावनेश्वरी वृषभानुसुतां देवीं तां नमामि हरिप्रियाम् अथ राधि काचं दुवाच देवदेवहादेवसृष्टिस्थितंतकारकवच देव कथयस्वदया निधे ईश्वर उवाच श्रृणु देवी वरारोहे कवचं जनमोऽ गोपितं सर्वतन्त्रेषु इदानीं प्रकटीकृतं या राधात्रिपुरादूत्युपविद्यासदातु सा उपविद्याक्रमद्देवि कवचं श्रीणुपार्वती जपपूजाविधानस्य फलं सर्वस्य सिद्ध स्थितं यत्र तत्र न वक्तव्यं कवचङ्गपितं महत् भक्तिहीनाय देवेशीद्विजनिन्दापराय च न शूद्रवाजिविप्राय वक्तव्यं परमेश्वरे शिष्याय भक्तियुक्तं य शक्तिदीक्षरताय च वैष्णवाय विशेषेण गुरुभक्तिपराय वक्तव्यं परमेशानि मम वाक्यं न चन्यथा अस्य श्रीराधात्रैलक्यमङ्गलकवचस्य गोपिका ऋषिरनुष्टुप्छन्दः श्रीराधिका देवता महाविद्यासाधनगोप्यर्थे विनियोगः ओ पूर्वे च पातु सा शुभदायिनी ह्रीं पश्चिमे पातु सत्या सर्वकामप्रपूरिणी यं यं ह्रीं जम्बुवती पातु सर्वकामफलप्रदा उत्तरे पातु भद्रा ह्रीं भद्रशक्तिसमन्विता ऊर्ध्वे पातु महादेवी क्लीं कृष्णप्रिया यशस्विनी अधश्च पातु मां देवी ओं पातालतलवासिनी अधरे राधिका पातु िं पातु हृदयं मम नमः पातु च सर्वङ्गं ये युता च पुनः पुनः सर्वत्र पातु मे देवी ईश्वरी भुवनेश्वरी वैं ह्रिं राधिका वै ह्रीं ऐं शिरः पातु मां क्लीं क्लीं राधिका वै क्लीं क्लीं दक्ष रक्षतु मम ह्रीं ह्रीं राधिका वै ह्रीं ह्रीं वामङ्गं रक्षतु पद्मिनी पद्मगन्धिनी ऐं ह्रीं राधिका वै ऐं ैं दक्षपादं रक्षतु मम क्लीं क्लीं ऐं ऐं राधिकायै ह्रीं ह्रीं ऐं ऐं क्लीं क्लीं ॐ सर्वाङ्गं मम रक्षतु ह्रीं राधिका वै ह्रीं वामपादं रक्षतु सदपद्मिनी रिंग राधिका वै ह्रृं अक्षिुम रक्ष मम ओं राधि काय ओं युग्मं सदा रक्षत मम ह्रृं राधि काय हृं नाशयुग्म सदा रक्ष मम ओ रिंग राधिका वै रिंग ओ दंतपंक्तिं सदा पातु सरस्वती ह्री भुवनेश्वरी ललाटं पात ह्रींग काली मे मुखमंडल सदा पतु ह्री रिंग रींग रिंग रिंग महिषमर्दिन््रिंग हृं महिषमर्दिनी द्वारकावासी सहस्रारं रक्षतु सदा मम ऐं ह्रीं ऐं मातङ्गीहृदयं सदा मम रक्षतु ह्रीं ऐं ह्रीं उग्रताराणाभिपद्मं सदा रक्षतु मम क्लिं ऐं क्लीं सुन्दरी क्लिं ऐं क्लीं स्वाधिष्ठानं लिङ्गमूलं रक्षतु मम लं ऐं लं पृथिवीभूदमण्डलं रक्षतु मम

भैरवीहसौ स्कन्धद्वयं रक्षतु मम ह्रीं अन्नपूर्णा ह्रीं घटं रक्षतु मम वैं ह्रीं ऐं वीजत्रयं सदा पातु पृष्ठदेशं मम ॐ महादेवः पातु सर्वं गं मे ॐ नारायणः पातु सर्वङ्गं सदा मम ॐ कृष्णः पातु सदा गोत्रं रुक्मिणीनाथः रुक्मिणी सत्यभामा च सव्यः जम्बुवती तथा लक्ष्मीमित्रमिन्धा च भद्रानाग्रजिता तथा एताः सर्वा युवतयः शोभनश्वासुलोचनः रक्षेयुर्मामस्तु दिक्षु सततं शुभदर्शनः ॐ नारायणश्च गोविन्दः शिरः पद्मदलक्षणः सर्वङ्गं मे सदा केशवः केशिहा हरिः इतीदं कवचं भद्रेतरि त्रैलक्यमङ्गलं शुभं पद्मिन्यः परमेशाुपविद्या सुसङ्गतं यः पठेत् पाठयेद्वापि सततं भक्तितत्परः निराहारजलत्यागी अयुतं वत्सरे यदा तदैव परमेशानि पद्मिनी वसतामियात् एतत्ते कथितं देवी कवचं भुविदुर्लभं फलमूलजलं त्यक्त्वा पठित संवत्सरं यदि पद्मिनी वशमायाति तदैव नगनन्दिनी अनेनैव विधानेन यः कवचं परं विष्णुलोकमवाप्नोति नान्यथा वचनं मम सङ्गोप्यपूजयेद्विद्यां महाविद्यां वरानने प्रकटार्थमिदं देवी कवचं प्रपठेत् सदा महाविद्यां विना भद्रे यः पठेत् कवचं प्रिये तदैव सहसा भद्रे इति वासुदेवरहस्ये राधा कुंभिपाक संवादे प्रिवासुदेवरह राधातंत्रे हरपार्वतीसंवादल्यमोहन समाप्तम् ओम तत्सत् ओम यदक्षरं परिभ्रष्टं मात्रहीनं च यद्भवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादत्सुरेश्वरि ओ